सरल भाषा संस्कृतं सरस भाषा संस्कृतं सरस सरल मनोज्ञ मंगल देव भाषा संस्कृतं मधुर। ओम अमृतेश्वरी नमः। सर्वेभ्यो नमो नमः। संस्कृतिन आचरणे संस्कृत भाषामध्ये वयं जानीमः। सनातन धर्मस्य उपदेष्टारः प्रचारकाः परिपालकाः च भारतदेशस्य महान्तः ऋषयः भवन्ति। धर्मो रक्षति रक्षितः इति प्रसिद्धवचनं सर्वे जानन्ति। धर्मप्रचरणाय महर्षिभिः स्वरूपिता भवति अस्मत् संस्कृतेः भाषारूपिणी संस्कृतभाषा। श्रावणमासस्य पौर्णमी ऋषिपर्वः अस्ति। तैः कृतकत्वात् तदेव दिनं संस्कृतदिनम् इति घोषणं भवति। प्रथमं संस्कृतदिनस्य घोषणम् आचरणं च नवषष्ट्युत्तर-एकोनविंशतितमे संवत्सरे अभवत्। अद्य श्रावणपौर्णमी अस्ति। संस्कृतभाषामधिकृत्य बहु वक्तव्यम् अस्ति। तां संस्कृतसम्पन्नाम् अधिकृत्य किञ्चित् शृणुमः, स्मरामः, अस्मत् संस्कृतिं वर्धयामः। संस्कृतभाषा अति प्राचीना भाषा भवति। बहवः भाषाः सन्ति, परन्तु संस्कृतभाषा शुद्धा भाषा भवति। यदा पाणिनि आचार्यः अष्टाध्यायी नाम्ना व्याकरणग्रन्थं रचितवान्, तदा संस्कृतभाषा संस्कृतमिति नाम्ना प्रसिद्धा अभवत्। वेदाः संस्कृतभाषायाम् एव लिखिताः भवन्ति। एतेषु या संस्कृतभाषा सा नूतनसाहित्यसंस्कृतभाषायाः काचित् भिन्ना भवति। व्याकरणविषये वैदिकसंस्कृतस्य लौकिकसंस्कृतस्य च किञ्चित् अन्तरं वर्तते। भाषापठने संस्कृतभाषा इण्डो यूरोपियन् भाषाकुटुम्बे अन्तर्भूता भवति। संस्कृतभाषायां लिखितेषु ग्रन्थेषु वेदाः प्राचीनतमाः भवन्ति। ब्राह्मणाः, आरण्यकाः तादृशाः ग्रन्थाः अपि संस्कृतभाषायामेव लिखिताः सन्ति। वेदाङ्गाः, वेदान्ताः, षड्दर्शनानि, इतिहासद्वयं, पुराणाः इत्यादयः अपि संस्कृतभाषायाम् एव लिखिताः सन्ति। पञ्चमहाकाव्यानि संस्कृतभाषायां लिखितानि सन्ति। रघुवंशः, कुमारसम्भवः महाकवि कालिदासविरचिते स्तः। कालिदासनाटकत्रयं च तेषु अतिप्रसिद्धं भवति अभिज्ञानशाकुन्तलं। कालिदासविरचितं मेघसन्देशं प्रसिद्धं खण्डकाव्यं भवति। श्रीशङ्कराचार्यविरचिताः ग्रन्थाः संस्कृतभाषायां लिखिताः भवन्ति। विष्णुसहस्रनामं, ललितासहस्रनामम् इत्यादयः बहवः स्तोत्रग्रन्थाः अपि संस्कृतभाषायां लिखिताः भवन्ति। भगवद्गीता बहु प्रसिद्धा भवति। पञ्चतन्त्रमपि प्रसिद्धं भवति। विश्वभाषासु अनुवादिताः भवन्ति सर्वे ग्रन्थाः। इदानीं संस्कृतभाषायाः प्रचलनं चलति। माता अमृतानन्दमयीदेवी अपि संस्कृतभाषापठनं प्रोत्साहयति। सा भाषा केवलं भाषा न अस्ति, अस्माकं संस्कृतिः भवति। पठतु संस्कृतं, वर्धतु साहोदर्यं, जयतु संस्कृतं, जयतु भारतम्। इतः परं संस्कृतछात्रौ ध्येयमन्त्रं गायतम्। देवभाषा संस्कृतम् पठामि संस्कृतं नित्यं, वदामि संस्कृतं सदा, ध्यायामि संस्कृतं सम्यक्, वन्दे संस्कृतमातरम्। संस्कृतस्य प्रचाराय नैजं सर्वं ददाम्यहम्। संस्कृतस्य सदा भक्तो वन्दे संस्कृतमातरम्। पठामि संस्कृतं नित्यं, वदामि संस्कृतं सदा, ध्यायामि संस्कृतं सम्यक्, वन्दे संस्कृतमातरम्। संस्कृतस्य कृते जीवन्, संस्कृतस्य कृते यजन्, आत्मानं माहुरं मन्ये, वन्दे संस्कृतमातरम्। वन्दे संस्कृतमातरम्। वन्दे संस्कृतमातरम्। वेदभाषा